कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञविभागयोगः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोः ज्ञानं क्षेत्रज्ञानं मतं मम। क्षेत्रं यच्चयादृच्च यद्विकारि यतश्चेत् सदैव यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियोऽपराः। इच्छाचेतस्सु तद्दुःखं सङ्घातस्येनाभिः एतत्क्षेत्रं समासेन सविकारं गावृतम्। अमानित्वमदम्बित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविचारः। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजराव्याधि दुःखदोषानुदर्शनम्। असक्तिरविष्वङ्गः उद्धदाराग्रहादिषु नित्यं च समचितत्वम् इष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विवितते सेवित्वम् अनविद्यन संसदि। अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानादर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यततोऽन्यथा। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तं नाम नासतिष्ठते। शिरोमुखं सर्वप्रकृतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभुक्चैव निर्गुणं गुणभोक्तृ च। अयन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मं दूरस्थं चान्तिके च तत्। अविपतं च भूतेषु विभक्तविभक्तस्थितं भूतभर्तृ च तत्त्वेयं रसिष्णुप्रभविष्णु च। गौरीशापमि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्। इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विद्यनादीमुपावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। कार्यकारणकर्तृत्वे हेतुप्रकृतिरुच्यते पुरुषः सर्वदुःखानां भोक्तृत्वे पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सर्वसर्गोऽनिजन्मसु। उपद्रष्टानुमन्ता च कर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषं परः। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वदा वर्तमानोऽपि न स भूयोऽपि जायते। ज्ञानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन च परे। अन्ये देवमजानन्तः श्रुत्वा नेत्यवभासते ते विचारि कर्मिरेव हृदयं कृतिपरायणाः। सत्त्वं सावरजङ्गमं क्षेत्रं संयोगात् तद्विद्धि भरतर्षभा। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्त विनश्यन्तं यः पश्यति स पश्यति। समं पश्यति सर्वत्र समवस्थितमीश्वरं नैष्ठ्यात्मनात्मानं ततो याति परां गतिम्। प्रकृतैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति। तद्भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा। अनादित्वात् परमात्मायमव्ययः शरीरस्थो
कौन्तेय न करोति न लिप्यते या सर्वगतं सोष्मात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तदात्मानोपलिप्यते श्वेतः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रं क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते पदम् क्षेत्रं क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते पदम् ॐ तत्सदिति